ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिविस्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। असाध्यसाधकस्वामिन् असाध्यं तव किं वद। रामधूतकृपां सिन्धो मत्कार्यं साधय प्रभो। अध चत्वारिंशः सर्गः। श्रुत्वा तु वचनं तस्य वायुसूनोर्महात्मनः उवाचात्महितं वाक्यं सीतासुरसुतोपमां। श्रुत्वा सुवचनं तस्य वायुसूनोर्महात्मनः उवाचात्महितं वाक्यं सीतासुरसुतोपमां। त्वां दृष्ट्वा प्रियवक्तारं सम्प्रहृष्यामि वानराम्। अत्तजां जातसव्येयं वृष्टिं प्राप्य वसुन्धरां। यथा तं पुरुषव्याघ्रं गात्रैः शोकाभिकर्षितैः संस्पृशेयं सकामाहं तदा कुरु दयां मयि। अभिज्ञानं च रामस्य दद्या हरिगणोत्तमां क्षिप्तामिषीकां काकस्य कोपादेकाक्षिशातनीं। मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्तुमर्हसि। स वीर्यवान् कथं सीतां हृतां समनुमन्यसे। वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमः एष चूडामणिर्दिव्यो मया सुपरिरक्षितः। एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघा। एष निर्यातितः सीमान् मया ते वारिसम्भवः। अतः परन्न शिक्ष्यामि जीवितुं शोकलालसाम्। असह्यानि च दुःखानि वाचश्च हृदयश्चिदः। राक्षसीनां सुघोराणां त्वत्कृते मर्शयाम्यहं। धारयिष्यामि मासन्तु जीवितं शत्रुसूदनां। मासादोर्ध्वन्न जीविष्ये त्वया हीनारुपात्मजां। घोरो राक्षसराजोऽयं दृष्ट्यच्च न सुखामयीं। त्वां च श्रुत्वा विसज्यन्तं न जीवेयमहं क्षणम्। वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम्। अदाब्रवीन्महातेजा हनुमान् मारुतात्मजः। त्वच्चोकविमुखो रामो देवि सत्त्वेन ते शपे। रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते। कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम्। इमं मुहूर्तं दुःखानामन्तं द्रक्ष्यसि भामिनीं। तावुभौ पुरुषौ व्याघ्रौ राजपुत्रावरिन्धमौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः। हत्वा तु समरे क्रूरं रावणं सह बान्धवं। राघवौ त्वां विशालाक्षि स्वां पुरीं प्रापयिष्यतः। यत्तु रामो विजानीयादविज्ञानमनिन्दिते यत्तु रामो विजानीयादविज्ञानमनिन्दिते। प्रीतिसंजननं तस्य भूयस्त्वं दातुमर्हसि। साब्रवीद्धत्तमेवेति मया विज्ञानमुत्तमम्। एतदेव हि रामस्य दृष्ट्वा मत्केशभूषणम्। श्रद्धेयं हनुमन्वाक्यं तव वीर भविष्यति। सतं मणिवरं गृह्य श्रीमान् प्लवगसत्
पुरुषोत्तमः प्रणम्य शिरसा देवीं गमनायोपचक्रमे तमुत्पातकृतोत्साहमवेक्ष्य हरिपुङ्गवं वर्धमानं महावेगमुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा हनुमन् सिंहसङ्कासौ भ्रातरौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्नामयम् यदा स च महाबाहुर्मां तारयति राघवः अस्माद्दुःखामुसंरोधात् त्वं समादातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिर्भिः परिवस्यनं च ब्रूयास्तु रामस्य गतः समीपं शिवश्च ते द्वास्तु हरिप्रवीरा स राजपुत्र्या प्रतिवेदितार्धः कपिकृतार्धः परिहृष्टचेताः अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं ह्युदीचीं मनसा जगाम स राजपुत्र्या प्रतिवेदितार्धः कपिकृतार्धः परिहृष्टचेताः अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं हृदीचीं मनसा जगाम इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 40 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अनुमन्यत्नमास्थाय दुःखक्षयकरो भव। अध 41 सर्गः स च वाग्निप्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्माद्देशादपक्रम्य चिन्तयामास वानरः स च वाग्निप्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्माद्देशादपक्रम्य चिन्तयामास वानरः अल्पशेषमिदं कार्यं दृष्टेयमसि ते क्षणं त्रीणुपायानतिक्रम्य चतुर्दहिव दृश्यते न सामरक्षस्सु गुणाय कल्पते न दानमर्दोपचितेषु यज्यते न वेदसाध्या बलदर्पिता जनाः पराक्रमस्त्येव ममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कच्चदिहोपपद्यते अत प्रवीरा हिरणे हि राक्षसाः कदञ्चिदीयुर्यदिहाद्वमार्दवम् कार्ये कर्मणि निर्दिष्टेयो बहून्यपि साधयेतु पूर्वकार्याविरोधेन स कार्यं कर्तुमर्हसि न ह्येकः साधको हेतुस्वल्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद समर्थोर्धसाधने यो ह्यर्थं बहुधा वेद समर्थोर्धसाधने इहैव तावत्कृतनिश्चयो ह्यहं यदि व्रजेयं प्लवगेश्वरालयं परात्मसम्मर्दविशेषतत्त्ववितो ततः कृतं स्यान्ममवस्य शासनम् कदन्नु कल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह तदैव कल्मात्वबलं च सारवत् समां सम्मानयेन्मां च रणे दशाननः ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलप्रयोगिनं हृदिस्थितं तस्य मतं बलं च वै सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपममुत्तमं वनन्नेत्रमनःकान्तं नानाद्रुमलतायुतम् इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यसि दशाननः ततो महस्वास्य महारथद्वीपं बलं समादेक्ष्यति राक्षसाधिपः त्रिशूलकालाय सपट्टसायुधं ततो महद्युद्धमिदं भविष्यति अहं तु तैः संयन्ति चण्डविक्रमैः समेत्य रक्षोभिरसह्यविक्रमः
निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि कपीश्वरालयं ततो मारुतवत् क्रुद्धो मारुतिर्भीमविक्रमः ऊरुवेगेन महता ध्रुमान् क्लेप्तुमदारभत ततस्तु हनुमान् वीरो बभञ्ज प्रवदावनं मत्तद्विजसमागुष्टं नानाद्रुमलतायुतं तद्वनं मदितैर्वृक्षैर्भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवा प्रियदर्शनं नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किलशयैः क्लान्तैः क्लान्तद्रुमलतायुतं न बभौ तद्वनं तत्र दावानलहतं यदा व्याकुलावरणारेजुर्विह्वला इव लताः लतागृहैश्चित्रगृहैश्च नाशितैर्महोगरैर्व्यालमृगैश्च निर्धुतैः शीलागृहैरुन्मदितैस्तदा गृहैः शीलागृहैरुन्मदितैस्तदा गृहैः प्रनष्टरूपं तदभून्महाध्वनं शिलागृहैरुन्मदितैस्तदा गृहैः प्रनष्टरूपं तदभून्महध्वनं सा विह्वला शोकलता प्रसन्नां सा विश्वला शोकलता प्रतानां वनस्थली शोकलता प्रदानाम् जाता दशस्य प्रमदावनस्य कपेर्बलाद्यप्रमदावनस्य शतस्य कृतार्धपतेर्महाकपिर्महद्व्यलीकं मनसो महात्मनः युयुस्सुरेको बहुभिर्महाबलैः श्रियाज्वलं स्तोरणमास्तितः कपिः शतस्य कृतार्धपतेर्महाकपिर्महद्व्यलीकं मनसो महात्मनः ययुस्सुरेको बहुभिर्महाबलैः श्रियाज्वलं स्तोरणमास्तितः कपिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 41 सर्गः समाप्तः। आपदमपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कालनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्तमास्ताय दुःखक्षयकरो भव। ततम् अथ द्विशत्वारिंशः सर्गः सर्गः ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः ततः पक्षिनिदानेन वृक्षभङ्गस्वनेन च बभूवस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसाञ्च निमित्तानि क्रूराणि प्रतिपेदिरे ततो गतायां निद्रायां राक्षस्यो विवृताननाः तद्वनं तदुसुर्भग्नं तञ्च वीरं महाकपिं सता दृष्ट्वा महाबाहुर्महासत्तो महाबलः चकार सुमहाद्रूपं राक्षसीनां भयावहं ततस्तं गिरिसङ्काशमिति कायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्चुर्जनकात्मजां कोऽयं कस्य कुतो वायं किन्निमित्तमहागतः कथं त्वया सहानेन संवादकृतयुत्युताम् आचक्ष्वणो विशालाक्षिमाभूत्ते सुभगे भयं संवादमसितापाङ्गे त्वया किं कृतवानयम् अदाब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां भीमरूपाणां विज्ञाने मम का गतिः यूयमेवाभिजानीत योऽयं यद्वा करिष्यति अहिरेव ह्येह पादान् विजानाति न संशयः अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयम्
वेद्मि राक्षसमेवैनं कामरूपिणमागतं वैदेह्यावचनं श्रुत्वा राक्षस्यो विद्रुतादिशः स्थिता काश्चिद्गता काश्चिद् रावणाय निवेदितुं रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीममाख्यातुमुपचक्रमुः अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसन्देहं संवादतिष्ठत्यमितविक्रमः न च तं जानकी सीता हरिं हरिणलोचनाम् अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेन तद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता स तेन न विनाशितः जानकी रक्षणार्थं वा श्रमाद्वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिता प्रवृद्धस्यं सुभावृक्षः स तेनाभिरक्षितः तस्योग्ररूपस्योग्रत्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन तद्वचनं च विनाशितं मनः परिगृहीतां तां तव रक्षो गणेश्वर कः सीतामभिभाषेत यो न स्यात् त्यक्तजीवितः राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः उताग्निरिव जज्वालकोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नास्रबिन्दवः दीप्ताभ्यामिव दीपाभ्यां साक्षिषस्नेहबिन्दवः आत्मनः सदृशान् शूरान् किङ्करान् राक्षसान् व्याधिदेशमहातेजनिग्रहार्थं हनूमतः तेषामसीति साहस्रं किङ्कराणां तरस्विनां निर्ययुर्भवना तस्मात् कूटमुद्गरपानयः महोदरा महादंसा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः ते कपिन्तम् असमासाद्य तोरणस्तमवस्थितम् अपिबेतुर्महावेगाः पतङ्गा इव पावकम् ते गताभिर्विचित्राभिः परहैः काञ्चनाङ्गदैः आजग्नुर्वानरश्रेष्ठं शरैश्चादित्यसन्निभैः मद्घरैः पट्टिसैः शूलैः प्रासतोमरशक्तिभिः परिवार्य हनुमन्तं सहसा तस्तुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षिता वा विद्यलाङ्गूलं ननाद च महास्वनम् स भूत्वा समहाकायो हनुमान् मारुतात्मजः दृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता सानुनाधिना पेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्दो गमिष्यामि मिषतां सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतम् स्वामि सन्देशनिःशङ्कास्ततस्ते राक्षसा कपिं चित्रैः प्रहरणैर्भीमैरभिपेतुस्ततस्ततः सतैः परिवृतः शूरैः सर्वतः स महाबलः
आससादाय संभीमं परिगं तोरणाश्रितं सतं परिगलादाय जगान च निशाचरान् सपन्नगमिवादाय स्फुरन्तं विनता सुतः विचचाराम्भरे वीरः परिगृह्य च मारुतिः स हत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरः तोरणं समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित् तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणायन्यवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समादिदेश प्रतिमं पराक्रमे प्रहस्तपुत्रं समरेषु जदम् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समादिदेश प्रतिमं पराक्रमे प्रहस्तपुत्रं समरेषु दुर्जरम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 42 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अद 43 सर्गः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः वनं भग्नं मया चैत्यप्रासादो न विनाशितः। ततः स किङ्करान् हत्वा हनुमान् ध्यानमास्थितः वनं भग्नं मया चैत्यप्रासादो न विनाशितः। तस्मात् प्रासादमप्येवमिमं विध्वंसयाम्यहम् इति सन्त्यत्य मनसा हनुमान् दर्शयन् बलं चैत्यप्रासादमाप्लुत्य मेरुशृङ्गमिवोन्नतम् आरुरोह हरिश्रेष्ठो हनुमान् मारुतात्मजः आरुह्य गिरिसङ्कासं प्रासादं हरियूदपः बभौ ससुमहातेजाः प्रतिसूर्य इवोदितः सम्प्रदुष्य च दुर्दर्शं चैत्यप्रासादमुत्तमम् हनुमान् प्रज्वलल्लक्ष्मां पारियात्रोपमो भवतु स्वभूत्वा सुमहाकायः प्रभावान् मारुतात्मजः दृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्या स्फोटितशब्देन महता श्रोतृघातिनां पेतुर्विहङ्गमास्तत्र चैत्यपालाश्च मोहिताः अस्त्रविज्ञयतां रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेनाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समुद्राद्दो गमिष्यामि मिषतं सर्वरक्षसाम् एवमुक्त्वा महाबाहुश्चैत्यस्तो हरियूदपः ननाद भीमनिर्हृदो राक्षसां जनयन् भयम् तेन शब्देन महता चैत्यपालास्य तं ययुः गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परस्वधान् विसृजन्तो महाकाया मारुतिं पर्यवारयन् ते गताभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजग्नुर्वानरश्रेष्ठं बाणैश्चादित्यसन्निभैः आवर्तयव गङ्गायास्तो यस्य विपुलो महान् परिक्षिप्य हरिश्रेष्ठं सबभौ रक्षसाङ्गणः ततो वातात्मजक्रुद्धो भीमरूपं समास्थितः प्रासादस्य महान्तस्य स्तम्भं हेम परिष्कृतम् उत्पाटयित्वा ये वेगेन हनुमान् पवनात्मजः ततस्तं भ्रामयामास शतधारं महाबलम् तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यताम्
दह्यमानं ततो दृष्ट्वा प्रासादं हरियूदपः स राक्षसशतं हत्वा वज्रणेन्द्रयुवासुरान् अन्तरिक्षे स्थितः श्रीमान्निदं वचनमब्रवीत् मादृशानां सहस्राणि विशिष्टानि महात्मनां बलिनां वानरेन्द्राणां सुग्रीववशवर्तिनाम् आटन्ति वसुधां कृष्णां वयमन्ये च वानराः दशनागबला केचिद्दशगुणोत्तराः केचिन्नागसहस्रस्य बभूवस्तुल्यविक्रमाः सञ्चितौघबला केचिद्वायुबलोपमाः अप्रमेयबलाश्चान्ये तत्र सन्हरियूदपाः ये दृग्विदयस्तु हरिभिर्वृतो दन्तनकायुधैः शतैः शतसहस्रैश्च कोटिभिरयुतैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरी लङ्का न यूयन्न च रावणः यस्माद्विक्ष्वाकुणादेन बद्धं वैरं महात्मनाम् आगमिष्यति सुग्रीवः सर्वेषां वो निषूदनः नेयमस्ति पुरी लङ्का न यूयन्न च रावणः यस्मादिक्ष्वाकुनाथेन बद्धं वैरं महात्मनाम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 43 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध 44 सर्गः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्टो निर्जगामदनुर्धरः। सन्दिष्टो राक्षसेन्द्रेण प्रहस्तस्य सुतो बली जम्बुमाली महादंष्टो निर्जगामदनुर्धरः। रक्षमाल्याम्बरधरः सुग्रीरुचिरकुण्डलः महान् विवृत्तनयनश्चण्डः समरदुर्जयः। धनुश्चक्रधनुप्रख्यं महद्रुचिरसायकं विस्पारयानो वेगेन वज्राश निशमस्वनं तस्य विस्पारघोषेण धनुषो महदादिशः प्रदिशश्च नभश्चैव सहसा समपूर्यतां रथेन करयुक्तेन तमागतमुदीक्ष्य सः हनुमान् वेगसम्पन्नो जहर्ष च ननाद च तन्तोरणविटं कस्तं हनुमन्तं महाकपिं जम्बुमाली महाबाहुर्विव्याधनिशितैः शरैः अर्धचन्द्रेण वदने शिरस्येकेन कर्णिनां बाह्वोर्विव्याधनाराचैर्दशभिस्तं कपीश्वरं तस्य तच्छुशुभे साम्रं शिरेणाभिहतं मुखं शरदीवाम्बुजं पुल्लं विद्धं भास्कररश्मिना तस्य रक्तं रक्तेन रञ्जितं सुशुभे मुखं यदाकाशे महापद्मं सिक्तं चन्दनबिन्दुभिः चुकोपबाणाभिहतो राक्षसस्य महाकपिः ततः पार्श्वेति विपुलां ददर्श महतीं शिलाम् तरसा तां समुत्पाट्य शिक्षेप बलवद्भलीं तां शरैर्दशभिः क्रुद्धस्ताडयामास राक्षसः विपन्नं कर्म तद्दृष्ट्वा हनुमान् चण्डविक्रमः सालं विपुलमुत्पाट्य भ्रामयामास वीर्यवान् भ्रामयन्तं कपिं दृष्ट्वा सालवृक्षं महाबलं शिक्षेप स्वबहून् बाणान् जम्बुमाली महाबलः सालं चतुर्भिश्चिच्छेदवानरं पञ्चभिर्भुजे शिरस्येकेन बाणेन दशभिस्तुस्तनान्तरे सशरैः पूरिततनुक्रोधेन महतावृतः
तमेव परिगं गृह्य भ्रामयामास वेगतः अतिवेगोऽतिवेगेन भ्रामयित्वा बलोत्कटः परिगं पातयामास जम्बुमालेर्महारसीं तस्य चैव शिरो नास्ति न बहु न च जानुनीं तस्य चैव शिरो नास्ति न बाहू न च जानुनीं न धनुर्न रदो नास्या तत्र दृश्यन्तनेशवः स अतस्तरसा तेन जम्बुमाली महाबलः पपातनिहतो भूमौ चूर्णिताङ्गविभूषणः जम्बुमालिञ्च निहतं किङ्करांश्च महाबलान् चुक्रोधरावणश्रुत्वा कोपसंरक्तलोचनः सरोषसंवर्तितताम्रलोचनः प्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशासु निशासरेश्वरः सरोषसंवर्तितताम्रलोचनप्रहस्तपुत्रे निहते महाबले अमात्यपुत्रानतिवीर्यविक्रमान् समादिदेशासु निशासरेश्वरः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुश्चत्वारिंशः सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अध पञ्चचत्वारिंशः सर्गः ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुताः निर्ययुर्भवनात् तस्मात् सप्तसप्तार्चिवत्ससः ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुताः निर्ययुर्भवनात् तस्मात् सप्तसप्तार्चिवत्ससः महाबलपरिवारादनुष्मन्तो महाबलाः कुत्रास्त्रास्तविदां श्रेष्ठाः परस्परजयैषिणः ये मजालपरिक्षिप्तैर्ध्वजवद्भिः तोयदस्वननिर्घोषैर्वाजियुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्पारयन्तः संवृष्टास्तटित्वन्त युवाम्बुदाः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हतान् बभूव शोकसम्भ्रान्ताः सबान्धवसुहृज्जनाः ते परस्परसङ्घर्षा तप्तकाञ्चनभूषणाः अभिपेतुर्ननुमन्तं तोरणस्तमवस्थितं सृजन्तो बाणवृष्टिं ते रथगर्जितनिस्वनाः वृष्टिमन्तयुवाम्बोधा विचेरुर्नैऋताम्बुधाः अवकीर्णस्ततस्ताभिर्हनुमान् शरवृष्टिभिः अभवत् संवृताकारः शैलराडिव वृष्टिभिः ससरान्मोगयामास तेषामासु शरकपिः रथवेगञ्च वीराणां विचरन् विमलेऽम्बरे सतैः क्रीडन् धनुष्मद्भिर्व्योम्नि वीरप्रकाशते धनुष्मद्भिर्यदा मेघैर्मारुतप्रभुरम्बरे सकृत्वा निनदं घोरं त्रासयंस्तां महाचमुं चकार हनुमान् वेगं तेषु रक्तः सुवीर्यवान् तलेनाभ्यहनत् काञ्चित् पद्भ्यां काञ्चित् परन्तपः मुष्टिनाभ्यहनस्काञ्चित् नखैकाञ्चित् व्यदारयतु प्रममादोरसाकांसि दूरुभ्यामपरान् कपिः ऊरुभ्यामपरान् कपिः केचित् तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यममगतः सर्वं दिशो दशवयार्जितं विनेदुर्निस्वरन्नागानिपेतुर्भुवि वाजिनः भग्ननीडध्वजच्छत्रैर्भूश्च कीर्णाभवद्रथैः स्रवतारुदिरेनादस्रवन्त्यो दर्शिता पतिं विविधैश्च स्वरैर्लङ्का ननादविकृतं तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः
यो यः सुरन्यै पुनरेव राक्षसै तदोववीरोऽपि जगामतोरणम् सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमकपिः युयुः सुरन्यै पुनरेव राक्षसैः तदेव वीरोऽपि जगामतोरणम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 45 सर्गः समाप्तः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। अधः 46 सर्गः। हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारश्चकारमतिमुत्तमाम्। हतान् मन्त्रिसुतान् बुद्ध्वा वानरेण महात्मना रावणः संवृताकारश्चकारमतिमुत्तमाम्। स विरूपाक्षयूपाक्षौ दुर्धरं चैव राक्षसं प्रगसंभासकर्णं च पञ्चसेनाग्रनायकान् सन्धिदेशदशिग्रीवो वीरान्नयविशारदान् अनुमद्ग्रहणे व्यग्रान् वायुवेगसमान् युधिं यातसेनाग्रगाः सर्वे महाबलपरिग्रहाः सवाजिरदमातङ्गाः सकपिस्यास्य सामितिं यत्तैश्च खलु भाव्यं स्यात् तमासाद्य वनालयं कर्म चापि समाधेयं देशकालविरोधिनम्। न ह्यहन्तं कपिं मन्ये कर्मणा प्रतितर्कयन् सर्वदा तन्महद्भूतं महाबलपरिग्रहं भवेदिन्द्रेण वा सृष्टमस्मदद्दन्तपो बलात् स नागयक्षगन्धर्वा देवासुरमहर्षयः युष्माभिः सहितैः सर्वैर्मया सह विनिर्जिताः तैरवश्यं विदातव्यं व्यलीकं किञ्चिदेव नः तदेव नात्र सन्देहः प्रहस्य परिगृह्यताम् नावमान्यो भवद्भिश्च हरिर्धीरपराक्रमः दृष्टा हि हरयः पूर्वं मया विपुलविक्रमाः वालीश सह सुग्रीवो जाम्बुवांश महाबलः नीलः सेनापतिश्चैव ये चान्ये द्विदादयः नैवं तेषाङ्गविर्भीमा न तेजो न पराक्रमः न मतिर्न बलोत्साहो न रूपपरिकल्पनं महत्सत्त्वमिदं ज्ञेयं कपिरूपं व्यवस्थितं प्रयत्नं महदास्ताय क्रियतामस्य निग्रहः कामं लोकस्त्रयस्येन्द्राः सुसुरासुरमानवाः भवतामग्रतस्तानुं न पर्यास्तारणाजिरे तदापि तु न यज्ञेन जयमाकाङ्क्षतारणे आत्मारक्ष्यप्रयत्नेन युद्धसन्धिर्हि सञ्चला ते स्वामि वचनं सर्वे प्रतिगृह्य महौजसः समुत्पेतुर्महावेगाहुतास समतेजसः रथैर्मत्तैश्च मातङ्गैर्वाजिभिश्च महाजनैः शस्त्रैश्च विविधैः तीक्ष्णैः सर्वैश्चोपसिता बलैः ततस्तं ददृशुर्वीरा दीप्यमानं महाकपिम् रश्मिमन्तमिवोध्यन्तं स्वतेजो रश्मिमालिनं तोरणस्तं महोत्साहं महासत्तं महाबलं महामतिं महावेगं महाकायं महाबलं तं समीक्ष्यैव ते सर्वे दिक्षु सर्वास्वस्थिताः तैस्त्रैस्प्रहरणैर्भीमैरभिपेतुस्ततस्ततः तस्य पञ्चायता तीक्ष्णाः सितापीतमुखाः शिराः शिरस्युत्पलपत्राभा दुर्धरेण निपातिताः सतैः पञ्चभिराविद्धः शरैः शिरसि वानरः उत्पपादनदन् व्योम्नि दिशो दश विनादयन्
ततस्तु दुर्धरो वीरः सज्जकार्मुकः किरंशरशतैस्तीक्ष्णैरभिपेदे महाबलः स कपिर्वारयामास त्वं योऽम्निशरवर्षिणं वृष्टिमन्तं पयोदान्ते पयोदमिव मारुतः अर्ध्यमानस्ततस्तेन दुद्धरेणानिलात्मजः चकारनिधनं भूयो व्यवर्धत च वेगवान् स दूरं सहसोत्पत्य दुद्धरस्य रदे हरिः निपपात महावेगो विद्युद्राशिर्गिराविव ततः समदिताष्टास्वं रदं भग्नाक्षकूबरं विहायन्यपदद्भूमौ दुर्धरस्त्यक्तजीवितः तं विरूपाक्षयूपाक्षौ दृष्ट्वा निपतितं भुवि सञ्जातरोषौ दुर्दर्शा उत्पेततुरुररिन्दमौ सताभ्यां सहसोत्पत्त्यविष्टितो विमलेऽम्बरे मुद्गराभ्यां महाबाहुर्वक्षस्य विहतः कपिः तयोर्वेगवतोर्वेगं विनिहत्य महाबलः निपपात पुनर्भूमौ सुपर्णसमविक्रमः ससालवृक्षमासाद्य समुत्पाट्य च वानरः तावौ राक्षसौ वीरौ जगानपवनात्मजः ततस्तां स्त्रीन् हतान् ज्ञात्वा वानरेण तरस्विनाम् अभिपेदे महावेगः प्रहस्य प्रगसो हरिं भासकर्णश्च संक्रुद्धः सोलमादाय वीर्यवान् एकतः कपिशार्दूलं यशस्विनमवस्थितं पट्टसेनसिताग्रेण प्रगस प्रत्ययोधयत् भासकर्णश्च शूलेन राक्षसः कपिसत्तमं सताभ्यां विक्षतैर्गात्रैरसृग्दिग्धतनूरुहः अभवद्वानरक्रुद्धो बालसूर्यसमप्रभः समुत्पाट्य गिरे शृङ्गं समृगव्यालपादपं जगान हनुमान् वीरो राक्षसौ कपिकुञ्जरः ततस्तेष्ववसन्नेषु सेनापतिषु पञ्चसु बलन्तदवशेषञ्च नाशयामास वानरः अश्वैरस्वान् गजैर्नागान् योधैर्योधान् रथैरथान् स कपिर्नाशयामास सहस्राक्षयुवासुरान् अतैर्नागैश्चतुरगैर्भग्नाक्षैश्च महारथैः अतैश्च राक्षसैर्भूमि रुद्धमार्गा समन्ततः ततः कपिस्तान् ध्वजिनी पतीन्द्रने निहत्य वीरान् सबलान् सवाहनान् तदेव वीरः परिगृह्य तोरणं कृतक्षणकाल इव प्रजाक्षये ततः कपिस्तान् ध्वजनी पतीन्द्रने निहत्य वीरान् सुबलान् सवाहनान् तदेव वीरः परिगृह्य तोरणं कृतक्षणकाल इव प्रजाक्षये। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 40 सर्गः समाप्तः। आपदामभर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् अणुमन्यत्नमास्ताय दुःखक्षयकरो भव। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि च अतिरिक्तानि क्षमस्व पुरुषोत्तमः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। श्रीरघुनन्दन परब्रह्मणे नमः। ॐ शान्तिः शान्तिः शान्तिः।